कंस चाणूरमर्दनम देवकी परमानंदम कृष्णम वंदे जगद्गुरुम। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अत पञ्चदशोऽध्यायः। श्री भगवानुवाच ऊर्ध्वमूलमदशाकम् अश्वत्थं प्राहुरव्ययम् चन्दांसि यस्य पर्णानि यस्तं वेदस्तवेदवित् अधश्चोर्ध्वं त्रस्तास्तस्य शाखा गृणप्रवृद्धा विषयप्रवाला अधश्च मूलान्यनसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चाधिकृतसम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्त्वा ततः पदन्तपरिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिप्रसृता पुराणी निर्मान्नमोहाजितसङ्गदोष अध्यात्मनित्या विनिरुक्तकामा द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्भाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठान्येन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चापृत्कानमतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयान् स्तोत्रं चक्षुस्पर्शनं च रसमङ्घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि गुञ्जानं ग्राहुणान्वितं विमूढानां पश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्निवस्थितम् यतन्तोऽप्यकृतात्मानो नैनं पश्यन्न चेतसः। यदादित्यगतं तेजो जगद्भासैतेऽखिलं यच्चन्द्रसि यच्चाह्नो तत्तेजो विद्धि मामकम्। गामाविश्य च भूतानि धारयाम्यहमोजस पुष्णामि च दिश सर्व सोमभूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रित प्राणापानसमायुक्त पचाम्यन्नं चतुर्विधम्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनञ्च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत्वेन हृदेह चाहं द्वामिमौ पुरुषौ लोके चरस्याक्षरेव च करस्सर्वाणि भूतानि कूटस्थोऽक्षरोच्यते। उत्तमपुरुषस्त्वन्य परमात्मित्युदारुतः यो लोकत्रयमाविश्य विभर्तव्यय ईश्वरः। यस्माक्षरमतीतोऽहम् अक्षराद्दपि चोत्तमः अतोऽस्मि लोके वेदै च प्रथितः पुरुषोत्तमः। यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत। इति गुह्यतम् यसं शास्त्रम् इदमुक्तं मया नग भावबुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयो।
पञ्चदशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगेशं सच्चिदानन्दं वासुदेवरजप्रियं धर्मसंस्थाप्रकम्भीरं कृष्णं वन्दे जगद्गुरुम्।